वेलकम टू ईपीजी पाठशाला। सर्वेभ्यः भवद्भ्यः स्वागतं व्याहरामि। अहं विष्णुनम्बूद्रिः केरलेषु श्रीशङ्कराचार्य संस्कृतविश्वविद्यालये व्याकरणविभागे अध्यापकोऽस्मि। अद्य लघुशब्देन्दुशेखरे अच्चसन्धिप्रकरणे इकोयणचि इति सूत्रं प्राधान्येन अधिकृत्य पाठं विधास्यामः। अस्मिन् पाठे मुख्यांशाः सूत्रार्थः कार्यशब्दवादानुसारेण वा नित्यशब्दवादानुसारेण वा इति, तथा संहितायामिति वैषयिकाधिकरणे सप्तमी भवति इति। संहिता कयोः इकोयणचि इत्यत्र व्यवस्था स्थानेन्तरतमसूत्रेण वा यथासङ्ख्यसूत्रेण वा इति। प्रत्याहारेषु जातिपक्षो वा व्यक्तिपक्षो वा इति। शब्दनित्यत्वपक्षे शब्दकार्यतापक्षे च व्याकरणं कथं साध्वनुशासनं भवति इति। जातिपक्षे यथासङ्ख्यसूत्रमनादृत्य स्थानेन्तरतमसूत्रेण व्यवस्थायां किं फलं। द्वित्वं तत्र उपोद्घातः। अचोरहाभ्यां द्वे इति सूत्रम्। अनचि च इति सूत्रं, तत्रापि अनचि चेति सूत्रस्य विधिसूत्रत्वम्। अनचि इति प्रसज्यप्रतिषेधः तत्फलम्। उदाहरणे आक्षेपः समाधानं च। तथा नादिन्याक्रोशे पुत्रस्य तत्रत्य वार्तिके तत्परे च वा हतजग्धयोः इति। एतान् मुख्यान् विषयान् अधिकृत्य अयं पाठः। इकोयणचि इति सूत्रं षष्ठाध्याये संहितायाम् इत्यस्मिन् अधिकारे विद्यते। तथा च संहितायाम् इति पदमनुवर्तते। इकः यण् अचि संहितायाम् इति चत्वारि पदानि। एतैः चतुर्भिः पदैः योग्यपदाध्याहारेण च सूत्रार्थो वर्ण्यते। तथा हि सिद्धान्तकौमुद्याम् एवं सूत्रवृत्तिः दृश्यते। इकः स्थाने यण् स्यात् अचि संहितायां विषये इति। अत्र षष्ठीस्थाने योगा इति परिभाषानुसारेण स्थाने पदमध्याहृतं। संहितायामिति सप्तम्यन्तं भवति। तत्र वैषयिकाधिकरणे अर्थे सप्तमी इत्युच्यते। संहितायामिति पदे या सप्तमी सा सप्तमी वैषयिकाधिकरणे अर्थे भवति इति सूचयितुमेव सूत्रवृत्तौ विषये इति पदमध्याहृतम्। इकः स्थाने यण् स्यात् इति स्यादिति विधिलिङ्गन्तपदमध्याहृतं। तच्च इदं सूत्रं विधिसूत्रं भवति इति सूचयितुम्। लघुशब्देन्दुशेखरे इकोयणचि इति सूत्रव्याख्यानकाले एवं वाक्यं विद्यते। स्यादिति कार्यशब्दवादे इदम् इति। सिद्धान्तकौमुद्याम् इकः स्थाने यण् स्यात् अचि संहितायां विषये इति सूत्रवृत्तिं परामृश्य तत्र स्यादिति सूत्रवृत्तौ यत् पदं प्रयुक्तं तस्मिन् विषये नागेशः एतत् कथयति। कार्यशब्दवादे इदम्। स्यादित्यस्य कोऽर्थः? स्यादिति विधिलिङ्गन्तं पदं। भवेत्, भविष्यति, उत्पत्स्यते इत्यर्थः। इकः स्थाने यण् उत्पत्स्यते इत्युक्ते यस्य उत्पत्तिः उच्यते तत् पूर्वं न आसीत् इत्यर्थः। यदि तत् पूर्वमेव आसीत् तर्हि तद् उत्पत्स्यते इति वक्तुं न शक्यते। शब्दाः नित्याः इति खलु व्याकरणसिद्धान्तः। नित्येषु शब्देषु कूटस्थैः वर्णैः भवितव्यं। शब्देषु नित्येषु वर्णाः कूटस्थाः। वर्णानाम् उत्पत्तिः विनाशो विकारो वा मा भूत् न सम्भवति इत्यर्थः। तस्मात् पृच्छति नित्यः शब्दः इति व्याकरणसिद्धान्तश्चेत् इकः स्थाने यण् भविष्यति इत्यर्थक स्यादिति पदप्रयोगः कथं सङ्गच्छते इति। तत्र इदम् उत्तरं भवति कार्यशब्दवादे इदमिति। कार्यशब्दवादो नाम शब्दाः कार्याः इति वादः। कर्तुं शक्याः कार्याः, उत्पादयितुं शक्याः इत्यर्थः। यः उत्पादयितुं शक्यः स विनाशयितुमपि शक्यः। तथा च शब्दाः अनित्याः। अनित्याः ये शब्दाः तान् उद्दिश्य एवम् उक्तं स्यादिति। तत्र संशयः। के च अनित्याः शब्दाः?
ये बुद्धौ विद्यन्ते बुद्धिस्थाः शब्दाः नित्याः बुद्धौ सुधी उपास्य इति ईकारयुक्तं रूपं संकल्प्य तत्रत्यम् ईकारम् अपनीय तत्स्थाने यकारः क्रियते इदानीं शुद्ध्युपास्यः इति बुद्धिस्थः शब्दः उत्पादितः तद्वारा प्रयोगस्थस्य शुद्ध्युपास्य इति नित्यस्य शब्दस्य साधुत्वं निश्चीयते व्याकरणप्रक्रियया ज्ञातो यः शब्दः तत्समानः प्रयोगस्थशब्दः साधुः अन्यः असाधुः इत्येवं ज्ञानार्थं तत्र कार्यशब्दवादोऽपि अस्माभिराश्रीयते असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते इति न्यायेन नित्याः शब्दाः इति वादः नित्यशब्दवादः व्याकरणप्रक्रियया यः शब्दः प्रकृतिप्रत्यययोजनादिद्वारा निष्पाद्यते स शब्दः वस्तुतः पूर्वमेव अस्ति रेखागवयन्यायेन तु केवलं तस्मिन् विद्यमानानां वर्णानां प्रतिपादनं क्रियते यथा गवयं चित्रयितुम् इच्छन् चित्रकारः प्रथमम् एकां रेखां लिखति ततः लाङ्गूलं पादान् कर्णौ नेत्रे शृङ्गे इति क्रमेण एकैकम् अवयवं लेखनेन उत्पादयति तथा चित्रकारेण यदा एकैकः अवयवः लिख्यते न तदा वास्तविके गवि अवयवः उत्पद्यते सर्वावयवविशिष्टो गवयस्तु पूर्वमेव आसीत् इदानीमपि अस्ति भविष्यति च बुद्धौ तु चित्रलेखनक्रमेण उत्पत्तिविनाशादिकं भवति एतावता तत्र अनित्यत्वं वा नित्यत्वं वा अस्माभिः ज्ञातव्यं शुद्ध्युपास्यः इति नित्यस्य शब्दस्य कार्यशब्दवादानुसारेण कथं प्रक्रिया इति वदामि सुधीभिः उपास्यः इत्यर्थे सुधीशब्दस्य उपास्यशब्देन समासे सन्धौ च कृते शुद्ध्युपास्यः इति रूपम् उत्पद्यते सुधीभिस् उपास्य सु इत्यलौकिकविग्रहवाक्यं तत्र सुबोधातुप्रातिपदिकयोः इत्यनेन विभक्तेः लुक् सुधी उपास्य तत्र ईकारस्य यणादेशः सुध य उपास्य अनन्तरं धकारस्य द्वित्वं सुध ध य उपास्य पूर्वधकारस्य जष्ट्वं सुध ध य उपास्य शुद्ध्युपास्य इति सिद्धे ततः विभक्त्युत्पत्तिः शुद्ध्युपास्य सु तस्य रुत्वं शुद्ध्युपास्य रु एवञ्च शुद्ध्युपास्य रुत्वरोः विसर्गे च कृते शुद्ध्युपास्यः इति शब्दः उत्पाद्यते बुद्धौ शुद्ध्युपास्यः इति यः शब्दः इदानीं बुद्धौ उत्पादितः तत्समानः शुद्ध्युपास्यः इति प्रयोगस्थः शब्दः अन्यः तत्र ये वर्णाः ते तथैवासन् प्रागपि सन्ति च भविष्यन्ति च तस्मात् प्रयोगस्थे शब्दे नित्यता तस्मिन् प्रयोगस्थे शब्दे या आनुपूर्वी विद्यन्ते तस्याः आनुपूर्व्याः ज्ञानार्थम् अस्माभिः एषा प्रक्रिया विधीयते कौमुद्याम् एवं वाक्यमस्ति सुधी उपास्य इति स्थिते स्थानत आन्तर्याद् ईकारस्य यकारः इति सुधी इति ईकारस्य उपास्य इत्यत्रत्ये उकारे परे यकारादेशः क्रियते सुध य इति इको एणजि इति सूत्रेण अत्र संशयः इकः यणादेशो भवति इक् इत्युक्ते इ उ ऋ ळ इत्येते वर्णाः तत्र इ इत्युक्ते ह्रस्वः दीर्घः प्लुतो वा तत्र ह्रस्वस्य वा दीर्घस्य वा प्लुतस्य वा इवर्णस्य स्थाने यणादेशः भवति इत्युक्तम् तत्र यण् इत्युक्ते के वर्णाः यकारः वकारः रेफः लकारः इति चत्वारः चतुर्षु तेषु यकार एव इवर्णस्य स्थाने भवति इत्यत्र किं नियामकम् इति जिज्ञासायां दीक्षितः कथयति स्थानतः आन्तर्यात् ईकारस्य यकारः इति तत्र ईकारस्य स्थानं तालु भवति यकारस्यापि स्थानं तालु भवति तथा च स्थानतः सादृश्यात् ईकारस्य यकारः इति कौमुद्याम् उक्तम् अत्र शेखरे स्थानत इत्यादि इति प्रतीकम् उपादाय किञ्चित् विचारितं यथा
व्यक्तिपक्षे वा इदं वाक्यं जातिपक्षे वा इदं वाक्यम् इत्यादि। अत्र वर्णानां विषये पक्षद्वयं व्यक्तिपक्षः जातिपक्षः इति। व्यक्तिपक्षो नाम यदा शास्त्रकारः वर्णम् उच्चारयति तदा कः अभिप्रायः नाम व्यक्त्यभिप्रायेण वा तदुच्चारणम् उत जात्यभिप्रायेण वा इत्युक्ते अ इत्युच्चारणे सति यदा इदानीम् उच्चारितः अकारः स एव इति वा तदा आकारविशिष्टाः सर्वे अकाराः इत्यर्थो वा इत्यभिप्रायो वा इति। यथा इदानीं गौः क्षीरं ददाति इति वाक्ये गौः क्षीरं ददाति इत्युक्ते का गौः क्षीरं ददाति इति प्रश्नो न भवति। कुतः? तत्र गौः इत्युच्चारणं जात्यभिप्रायेण इति यः श्रोता सः जानाति। यदा तु इयं गौः शुक्ला इत्युच्यते तदानीम् इयं गौः इत्यत्र गौः इत्यनेन व्यक्तिरेव अभिप्रयते। एवं वर्णविषयेपि भगवान् पाणिनिः तत्र तत्र यदा वर्णम् उच्चारयति तत्र व्यक्त्यभिप्रायेण वा भगवतः उच्चारणम् उत जात्यभिप्रायेण वा इति संशयो जायते। तस्मात् तत्रापि व्यक्तिपक्षेपि गुणानां भेदगत्वं गुणानाम् अभेदगत्वम् इति अवान्तरपक्षद्वयं विद्यते। गुणानां भेदगत्वं नाम गुणाः न वर्णानां गुणाः नाम उदात्त अनुदात्त स्वरित आनुनासिक्यानि वर्णानां गुणाः। यद्गुणयुक्तः वर्णः उच्चारितः सः वर्णः तद्गुणयुक्त एव इति यदा अभिप्रायो भवति तदानीं गुणाः भेदकाः इत्यर्थः। नाम उदात्तः वर्णः उच्चार्यते चेत् अनुदात्तस्य वर्णस्य ग्रहणं नास्ति, अनुनासिकः वर्णः उच्चार्यते चेत् अननुनासिकस्य वर्णस्य ग्रहणं नास्ति इत्येवं गुणाः भेदकाः व्यक्तिभेदकाः इति पक्षः। गुणाः अभेदकाः इत्युक्ते यदा गुणवशात् षड्विधाः वर्णाः भवन्ति अकार एव षड्विधः उदात्तः अनुनासिकः ह्रस्वः अकारः अनुदात्तः अनुनासिकः ह्रस्वः स्वरितः अनुनासिकः ह्रस्वः इत्येवं त्रयः। एवं दीर्घेऽपि प्लुतेऽपि एवञ्च अनुनासिक अननुनासिकभेदेन द्वैविध्यम् उदात्तानुदात्तस्वरितभेदेन त्रैविध्यञ्च आधारीकृत्य षड् अकाराः भवितुमर्हन्ति। तत्र एकः षट्सु अवर्णेषु यः कश्चन एकः उच्चार्यते चेत् अन्ये पञ्चवर्णाः अपि तत्र गृह्यन्ते इति पक्षश्चेत् गुणाः अभेदकाः इति पक्षः। गुणानां व्यक्तिभेदकत्वं नास्ति, एका एव व्यक्तिः तदा तदा भिन्नभिन्नगुणान् आश्रयति इत्येव। एवञ्च गुणानाम् अभेदकत्वम् इति पक्षः स्वीक्रियते चेत् ह्रस्वदीर्घप्लुतभेदेन त्रिविधाः एव इवर्णाः नाम ह्रस्वः एकः दीर्घः एकः प्लुतः एकः इति। तत्र इक् इत्युक्ते इ उ ऋ ऋ इति चत्वारः इत्युक्तं। तत्र चतुर्षु एकैकोऽपि त्रयः ह्रस्वदीर्घप्लुतभेदेन। एवं वर्णाः अपि त्रयः ऋवर्णाः अपि त्रयः। ऋवर्णास्तु द्विविधाः यतः ऋवर्णस्य दीर्घो नास्ति। आहत्य 11 इकः सन्ति। गुणानां भेदकत्वम् इति पक्षश्चेत् अनुनासिक अननुनासिकभेदेन उदात्त अनुनासिकस्वरितभेदेन च 18 विधाः इवर्णाः सम्पद्यन्ते। एवं वर्णाः अपि 18 एवं ऋवर्णाः ऋवर्णास्तु 12 दीर्घाभावात् एवं भवन्ति। एवञ्च गुणानां भेदकत्वपक्षे इवर्णोऽपि 18 उवर्णोऽपि 18 ऋवर्णोऽपि 18 ऋवर्णः 12 आहत्य 66 इकः भवन्ति। यण्
इत्युक्ते या वा रा ला अनुनासिक अननुनासिकभेदेन यवलाः द्विविधाः या वा रा ला इति चत्वारः यणः एवं व्यक्तिपक्षे कार्यविधेययोः समसंख्यत्व अभावात् यथासंख्यमनुदेशसमानाम् इत्यस्य प्रवृत्तिः अत्र न सम्भवति तस्मात् व्यक्तिपक्षे स्थानेन्द्रतमः इति सूत्रेणैव व्यवस्था वाच्या तत्र यथासंख्यमनुदेशसमानां समसम्बन्धी विधिः यथासंख्यं बोध्यः इति खलु तत्र कार्यीभागेऽपि चत्वारः विधेयभागेऽपि चत्वारः एवं चेत् तत्र यथासंख्यमनुदेशसमानाम् इत्यनेन व्यवस्था इति वक्तुं शक्यते अत्र तु कार्यीभागे षट्षष्टिः इकः विधेयभागे चत्वारः एवञ्च समसंख्याकत्व अभावात् यथासंख्यसूत्रस्य अप्रवृत्तिः तस्मात् व्यक्तिपक्षे स्थानेन्द्रतमः इति सूत्रेणैव व्यवस्था वक्तुं शक्यते अत्र प्रश्नः गुणानां भेदगत्वपक्षे या या वा वा रेफः ला ला इति यणः सप्तविधाः खलु सन्ति यवलाः द्विधा इत्युक्तं रेफः एकः एवञ्च सप्त खलु यणः कथं चत्वारः इति कथितम् अत्र इदम् उत्तरम् अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रे अप्रत्ययः इति निषेधात् विधेयेन यण सवर्णग्रहणं नास्ति तत्र अणु सवर्णस्य ग्राहको भवति यदि प्रत्ययो न तत्र प्रत्ययपदस्य प्रतीयते विधीयते इति प्रत्ययः इत्यर्थः उच्यते तथा च विधेयः इत्यर्थः एवञ्च इको एणचि इत्यत्र यणिति विधेयः इति कृत्वा तेन विधेयेन यण सवर्णग्रहणं न भवति तस्मात् यावाराला इत्येते चत्वारः एव यणः अत्र पुनः प्रश्नः अनुनासिक अननुनासिकयोः भेदे खलु अणुदित्सूत्रप्रवृत्त्या अननुनासिकेन अनुनासिकस्य ग्रहणनिषेधश्च सम्भवति गुणानाम् अभेदगत्वपक्षे तु अनुनासिक अननुनासिकयोरभेदात् स्थानेन्तरतमसूत्रानुसारेण अनुनासिकस्य स्थाने अनुनासिक एव आदेशः कथं न स्यात् यथा दधि इत्यत्र धकारोत्तरवर्ती इकारः अणोप्रगृह्यस्य अनुनासिकः इति सूत्रेण अनुनासिकः विकल्पेन भवितुमर्हति यद्यपि तस्य असिद्धत्वं तथापि अनुनासिकविशिष्टस्य दधि इत्यस्य यदा अनुकरणं क्रियते तदा अनुनासिकस्य अनुकरणेपि अनुनासिकमेव भवति तदा तत्र अचिपरे अनुनासिकस्य इकारस्य स्थाने अनुनासिकः एव यकारः आन्तरतम्यात् प्राप्नोति निरनुनासिक एव तु इष्यते इदानीं दधि अत्र इति अनुनासिकश्चेदपि दधि अत्र इति अननुनासिकश्चेदपि दध्यत्र इति अननुनासिकः एव यकारः इष्यते अत्र इदम् उत्तरं भवति विधेयान्विषये गुणानाम् अभेदगत्वमिति पक्षो नास्ति विधेयान्विषये सर्वदा गुणानां भेदगत्वम् इत्येव पक्षः स्वीकार्यः इति सिद्धान्तः यद्गुणविशिष्टतया यो वर्णः विधीयते सः तद्गुणविशिष्टः एव भवति न तु गुणान्तरयुक्तः प्रकृते इको एणचि इत्यत्र यण् इति विधेयेन यण स्वसवर्णानाम् अनुनासिकानां ग्रहणं नास्ति इति कृत्वा निरनुनासिकाः एव यणः विधेयाः तस्मात् इको एणचि इत्यत्र विधेयाः चत्वार एव न तु सप्त एवञ्च ते च चत्वारः अननुनासिकाः तस्मात् यत्र कुत्रापि अनुनासिकस्थाने कारी अनुनासिको वा भवतु अननुनासिको वा भवतु आदेशस्तु अननुनासिकः एव भवति इति सिद्धान्तः एवं व्यक्तिपक्षे स्थानेन्द्रतमः इति सूत्रेणैव व्यवस्था वक्तुं शक्यते इति उक्तं जातिपक्षः यदा अवलम्ब्यते तदा यद्यपि अष्टादशविधाः विवर्णव्यक्तयः अष्टादशविधाः उवर्णव्यक्तयः
अष्टादशविधाः ऋवर्णव्यक्तयः 12 विधाः इळुवर्णव्यक्तयः च तथापि तासु विद्यमानजातिरेकैव इवर्णजातिः उवर्णजातिः ऋवर्णजातिः इळुवर्णजातिरिति चतस्रो जातयः इक् इत्यत्र तथा यजातिः वजातिः रजातिः लजातिः इति चतस्रो जातयः यण् इत्यत्र तथा च जातिपक्षे कार्यभागेऽपि विधेयभागेऽपि चतुष्टसंख्या समानतया विद्यते इति कृत्वा समसंख्यत्वात् यथासंख्यमनुदेशः समानामिति सूत्रेणापि व्यवस्था सुबचा स्थानेन्द्रतमसूत्रेण तु व्यवस्था उभयोरपि पक्षयोः सम्भवत्येव व्यक्तिपक्षेऽपि तत्र स्थानेन्द्रतम इति सूत्रेण व्यवस्था वक्तुं शक्यते यथासंख्यमनुदेशः समानामिति सूत्रेण वा व्यवस्था वक्तुं शक्यते इति तत्र स्थितिः एवं व्यक्तिपक्षे वा जातिपक्षे वा स्थानेन्द्रतमसूत्रेण व्यवस्था सम्भवति तत्र कश्चन प्रश्नो भवति यदि जातिपक्षे व्यक्तिपक्षे च स्थानेन्द्रतमसूत्रेण व्यवस्था सम्भवति तर्हि कौमुद्यां स्थानद आन्तर्यादीकारः ईकारस्य एकारः इति वाक्यं तत् किं जातिपक्षे वा व्यक्तिपक्षे वा इति संशयः तत्र उत्तरं यद्यपि व्यक्तिपक्षमाश्रित्यापि स्थानेन्द्रतमसूत्रेण व्यवस्था सुभजा तथापि जातिपक्षमाश्रित्यैव व्यवस्था वक्तव्या इत्युक्ते कौमुद्यां स्थानद आन्तर्यादीकारस्य यकारः इति वाक्यं यद्यपि व्यक्तिपक्षेऽपि समन्वये तत्र योजयितुं शक्यते तथापि जातिपक्षमाश्रित्यैव तद्वाक्यं योजनीयम् इति सिद्धान्तः कुतः इति चेत् प्रत्याहारेषु जातिपक्षः एव आश्रयणीयः इति भाष्यसिद्धान्तो वर्तते अन्यथा यदि प्रत्याहारेषु व्यक्तिपक्षः आश्रीयेत तदा दोषः विद्यते यथा इगा तदा को दोषः इति चेत् इगादिपदैः इक् इत्यादि पदैः ऊकारादीनाम् उपस्थापनं न सम्भवति इक् इत्युक्ते इ उ ऋ ळ् इति चत्वारः तत्र इकारः उच्चारितः स्वसवर्णम् ईकारं गृह्णीयात् परन्तु अनुच्चारिताः प्रत्यायिताः इक् प्रत्याहारेण प्रत्यायिताः उकारो वा ऋकारो वा ऋकारो वा स्वसवर्णान् न ग्रहीष्यति इति दोषः एवञ्च व्यक्तिपक्षे अयं दोषः प्रत्याहारविषये सर्वत्र वर्तते इक् पदेन उपस्थापिताः उकारः ऋकारः ऋकारश्च अनुच्चारिताः इति कृत्वा स्वसवर्णान् न ग्रहीष्यन्ति यदि तु यदा जातिपक्षः आश्रीयते तदा तु अयं दोषो नास्ति अणुदित्सवर्णस्य चेति वचनं विनापि सर्वोऽपि वर्णः स्वसजातीयान् स्वसमानजातीयान् अन्यान् वर्णान् गृहीष्यत्येव जातिपक्षाश्रयणं विना शास्त्रस्य निर्वाहोऽपि न सम्भवति यतः उदाहरणार्थं झलोझलि इति सूत्रं तेन सूत्रेण सकारलोपो विधीयते अवात् स ताम् वसुधातोः लुङि अवात्सीत् अवात्ताम् अवात्सुः इत्यत्र अवात् प्रक्रियायां क्रियमाणायाम् अवात् स ताम् इत्यवस्थायां सकारात् पूर्वः तकारः सकारात् परोऽपि तकारः तत्र तकारस्य पूर्वस्य तकारस्य झल्त्वं परस्यापि तकारस्य झल्त्वं तस्मात् तकारात् झलः परस्य सकारस्य लोपः स्यात् तकारे झलि परे इत्येवं तत्र समन्वयो वक्तव्यः परन्तु यदा व्यक्तिपक्षः अवलम्ब्यते तदा झल्पदेन या तकारव्यक्तिः स्वीक्रियते एका सा तकारव्यक्तिः कथं सकारात् पूर्वत्र स्थिता परत्रापि भवितुं शक्नुयात् इदानीं तकारव्यक्तिद्वयं वर्तते एका तकारव्यक्तिः झल्पदेन यदा गृह्यते तर्हि अन्या तकारव्यक्तिः तेन झल्पदेन वक्तुं न शक्यते तर्हि झलोझलि इति पूर्वत्र परत्र च एका एव व्यक्तिः भवितुं नार्हति इति कृत्वा कथमपि व्यक्तिपक्षे ईदृशे उदाहरणे झलोझलि इति सूत्रस्य प्रवृत्तिः उपपादयितुं न शक्यते तस्मात् जातिपक्षः एव आश्रयणीयः प्रत्याहारनिर्देशेषु इति भाष्यसिद्धान्तः वर्तते
भवतु प्रत्याहारेषु जातिपक्षः इति भाष्यकारसिद्धान्तः, परन्तु सूत्रकारस्य सम्मतिः अस्मिन् विषये अस्ति वा? अणुदित्सवर्णस्य जाप्रत्ययः इति सूत्रं रचयन् सूत्रकारः किं प्रत्याहारेषु जातिपक्षम् अनुमन्यते वा इति जिज्ञासा भवति। अत्र उत्तरं सूत्रकारस्यापि सम्मत एव अयं पक्षः। अन्यथा ल्वादिभ्यः इत्यादि निर्देशाः सूत्रकारस्य नोपपद्येर। ल्वादिभ्यः इति सूत्रं विद्यते। तत्र लू आदिभ्यः इति स्थिते लू इत्यत्रत्यस्य ऊकारस्य आकारे परे इगो एणचि इति सूत्रेण खलु यणादेशे एल्लुवादिभ्यः इति तत्र निर्देशः भवति। तत्र प्रत्याहारेषु यदि व्यक्तिपक्षः आश्रीयते तर्हि ऊकारस्य यणादेशः केन सूत्रेण भवति? ऊकारस्य ग्रहण तत्र इक्पदेन ईकारस्य ग्रहणं भवितुमर्हति। उकारस्य ऋकारस्य ऋकारस्य एतेषामपि तत्र इक्पदेन ग्रहणं सिद्ध्यति, परन्तु अनुच्चारितेन उकारेण वा ऋकारेण वा ऋकारेण वा स्वसवर्णानां ग्रहणं न सम्भवति इति कृत्वा कथम् ऊकारस्य लू इति ऊकारस्य स्थाने वकारादेशः इको एणचि इति सूत्रेण कथं सम्भवति? सूत्रकारेण तु वकारादेशः कृतः, तेन ज्ञायते प्रत्याहारेषु जातिपक्षः अस्ति इति सूत्रकारोऽपि अङ्गीकरोति इति। पूर्वं स्यादिति प्रतीकवादाय कार्यशब्दवादे इदम् इत्युक्तं, तद्विषये किञ्चित् उक्तमासीत्। तत्र प्रतिपादितं तत्र नित्यशब्दवादोऽप्यस्ति कार्यशब्दवादोऽप्यस्ति। अत्र प्रश्नः व्याकरणस्य साध्वनुशासनत्वं नित्यशब्दवादे कार्यशब्दवादे च कथं घटते इति। यदि नित्यशब्दवादे यदि नित्यशब्दाः नित्याः तर्हि सर्वदा सिद्धाः एव, न ते व्याकरणशास्त्रेण साधनीयाः सन्ति। एवञ्च व्याकरणशास्त्रं व्यर्थं, किन्तु सर्वैः उच्यते व्याकरणं साधुशब्दानुशासनम् इति। तत् कथं घटते इति प्रश्नः। इदम् उत्तरं यदिह शास्त्रे परिनिष्ठितेन नाम प्रक्रियालभ्येन कार्येण शब्देन ज्ञाप्यं नित्यं शब्दस्वरूपं तत् साधु ततोऽन्यत् असाधु इति ज्ञापनार्थं शास्त्रम्। साध्वनुशासनम् इत्यस्य साधुशब्दज्ञापकम् इत्यर्थः। बुद्धौ प्रक्रियासोपानानि कल्प्यन्ते। तत्र अन्तिमसोपाने यद्रूपं निष्पद्यते तत् सदृशं रूपं साधु इति ज्ञापनार्थं शास्त्रम्। एवञ्च प्रक्रियालभ्यस्य अनित्यशब्दस्य बुद्धौ विद्यमानस्य प्रयोगस्थस्य नित्यशब्दस्य च ज्ञाप्यज्ञापकभावः। रेखागवयस्य वास्तविकगवयस्य च यथा ज्ञाप्यज्ञापकभावः तथा। एकं चित्रं विलिख्य अस्मिन् चित्रे यदृश्यते तद्गवयः इत्युपदेशं श्रुत्वा बालः पश्चात् तत्सदृशरूपविशिष्टं जन्तुम् अन्यत्र पश्यन् अध्यवस्यति अयं गवयः इति। एवं प्रक्रियासोपानेषु अन्तिमसोपाने यद्रूपं दृश्यते उपदिश्यते परिनिष्ठितत्वेन एतत् सदृशं प्रयोगस्थं रूपं साधु इति वयं स्वीकुर्मः। कार्यशब्दवादे तु परिनिष्ठितरूपसम्पादकं व्याकरणं, नाम प्रक्रियासोपानानि भवन्ति। तत्र प्रथमसोपानं द्वितीयसोपानम् इत्येवम् अन्तिमसोपानपर्यन्तं तत्र सोपानानि कल्प्यन्ते। तत्र अन्तिमसोपानं परिनिष्ठा भवति। तत्र परिनिष्ठातः पूर्वं विद्यमानेषु सोपानेषु प्रवर्तमानस्य सूत्रस्य पृथक् साध्वनुशासनत्वं नास्ति। सर्वेषां परिनिष्ठार्थम् अपेक्षितानां सूत्राणां समुदायस्यैव तत्तत् परिनिष्ठितरूपं प्रति शास्त्रत्वं। तत्र शास्त्रम् इति पदस्य सूत्रम् इत्यर्थः, क्वचित् सूत्रसमुदायः इत्यपि ग्राह्यम् इत्यर्थः। इदानीं
जातिपक्षे यथासंख्यमनुदेशः समानामिति सूत्रेण वा स्थानेन्तरतमसूत्रेण वा व्यवस्था सुबचा इति पूर्वं प्रतिपादितम्। तर्हि जातिपक्ष एव भाष्यकारसिद्धान्तः इत्यपि इदानीं प्रतिपादितम्। तर्हि किमर्थं जातिपक्षे स्थानत आन्तर्यादीका ईकारस्य यकारः इति स्थानेन्तरतमसूत्रेणैव कौमुद्यां व्यवस्था कथिता, यथासंख्यसूत्रेण व्यवस्था कुतो नोक्ता कौमुदीकृता इति कश्चन संशयः उदीयात्। तत्र शेखरे एवं पंक्तिरस्ति, एतेन स्थानप्रमाण उभयान्तरतमे ह्रस्वे इकारे यणादेशः चरितार्थः कथं दीर्घे स्यात् इत्याक्षेपः प्रत्युक्तः इति। अत्र किञ्चित् विचारणीयमस्ति। स्थानेन्तरतमः, स्थानेन्तरतम षष्ठीस्थाने योगा, स्थानेन्तरतम उरण्यपरः इत्येवं सूत्रक्रमे स्थानेन्तरतमः उरण्यपरः इति वा स्थानेन्तरतमे उरण्यपरः इति वा पदच्छेदः इति स्थानेन्तरतमसूत्रे सप्तम्यन्तपक्षो वा सप्तम्यन्तपाठो वा प्रथमान्तपाठो वा इति कश्चन विचारः भाष्ये वर्तते। एतेन स्थानप्रमाणो उभयान्तरतमे ह्रस्वे चरितार्थः यणादेशः दीर्घे कथं स्यादित्याक्षेपः प्रत्युक्तः इति शेखरवाक्यस्य अयमाशयः। एतेन इत्युक्ते जातिपक्षेऽपि यथासंख्यसूत्रं विहाय स्थानत आन्तर्यादीकारस्य यकारः इति स्थानेन्तरतमसूत्रेणैव व्यवस्था कथनेन स्थानप्रमाण उभयान्तरतमे ह्रस्वे इकारे यणादेशः चरितार्थः। नाम यकार यणादेशः तत्र य वा र ल इति अर्धमात्रिकाः चत्वारो वर्णाः। तत्र यकारस्य अर्धमात्रिकस्य ह्रस्वः इकारः प्रमाणतः सदृशः, दीर्घः ईकारः द्विमात्रिकः मात्रादृष्ट्या सदृशः न। नाम सादृश्यं विद्यते चेदपि अर्धमात्रिकस्य यकारस्य तालुस्थानिकस्य एकमात्रिकः तालुस्थानिकः ह्रस्वः इकारः अन्तरतमः। तर्हि इकोयणचि इति सूत्रं ह्रस्वे इवर्णे चरितार्थं। तर्हि ह्रस्वे इवर्णे चरितार्थस्य तस्य सूत्रस्य सुधी उपास्यः इत्यादि स्थले दीर्घस्थले कथं प्रवृत्तिः इत्याक्षेपः कस्मिंश्चित् ग्रन्थे कृतः। तम् आक्षेपं परिहरति स्थानत आन्तर्यादीकारस्य यकारः इति वाक्येन कौमुदीकारः इति व्याचष्टे शेखरकारः। कुतः स्थानत आन्तर्यादिति कथनेन प्रमाणादिकृतसादृश्यस्य अनादरः। स्थानत आन्तर्यादिति कथयन् कौमुदीकारः स्थानतसादृश्यस्यैव प्राधान्यं प्रमाणादिकृतसादृश्यस्य प्राधान्यं नास्ति इत्यभिप्रैति। स्थानतः अर्थतः गुणतः प्रमाणतः इति चतुर्विधानि सादृश्यानि भवितुमर्हन्ति। तत्र स्थानतः आन्तर्यमेव सर्वतः प्रबलम् इत्यपि सूचयति तत्र तथा कथयन् कौमुदीकारः। किञ्च स्थानेन्तरतमे इति यदा सप्तम्यन्तपाठः स्वीक्रियते तदानीम् आदेशतः सादृश्यपरीक्षा भवति। अस्य आदेशस्य सदृशतमः अन्तरतमः स्थानी कः इति प्रश्नः इति जिज्ञासा तदा भवति यदा स्थानेन्तरतमे इति सप्तम्यन्तपाठः आश्रीयते। स तु पाठः भाष्यकृतैव तिरस्कृतः
स्थानेन्तरतमः इति प्रथमान्तपाठे एव सिद्धान्तः इति भाष्यकृता स्वीकृतत्वात् यकारस्य यणादेशे यकारस्य सदृशतमः इक् कः वकारस्य सदृशतमः इक् कः इत्येवं प्रश्नः एव नास्ति। तस्मात् जातिपक्षः प्रत्याहारविषये आश्रीयते। यद्यपि यथासङ्ख्यासूत्रेण इकोयणिजि इत्यत्र व्यवस्था वक्तुं शक्यते, तथापि स्थानत आन्तर्यादीकारस्य यकारः इति कथयन् कौमुदीकारः स्थानेन्तरतमः इति प्रथमान्तपक्षं स्वीकरोति। तेनैव अत्र व्यवस्था वक्तव्या इति तत्र स्वीकरोति इति स्पष्टम्। अनचि च इति सूत्रेण द्वित्वं विधीयते। तत्र व्याकरणे षाष्ठम् आष्टमिकञ्च द्वित्वमस्ति। षष्ठाध्याये धातोः द्वित्वम् उच्यते, अष्टमाध्याये पदस्य द्वित्वं वर्णस्य द्वित्वं च उच्यते। वर्णस्य द्वित्वम् अष्टमे चतुर्थपादे विद्यते। अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र चाकल्यस्य दीर्घादाचार्याणाम् इति सप्तभिः सूत्रैः द्वित्वव्यवस्था क्रियते। दुष्प्रयोगो द्वित्वं स्थाने द्वित्वम् इति पक्षद्वयमस्ति द्वित्वविषये। दुष्प्रयोगो द्वित्वम् इति सिद्धान्तः। द्वित्वविधायकेषु द्वे इति शब्दः प्रयुज्यते। यरः द्वे इत्येवं। द्वे इत्यस्य उच्चारणे इति विशेष्यशब्दः अध्याह्रियते। उच्चारणक्रियानिरूपितकर्मणि षष्ठी भवति यरः इति, न तु स्थानषष्ठी। यरं द्विः उच्चारयेत् इत्येवम् अर्थः। यरोनुनासिके अनुनासिको वा इत्यतः यरः इति षष्ठ्यन्तमनुवर्तते। अचः इति पञ्चम्यन्तम्। अचः यरः द्वे इति पदत्रयं द्वित्वसूत्रेषु सर्वेषु व्याप्नोति। यरोनुनासिके अनुनासिको वा इति सूत्रात् वा पदमनुवर्तते। अचोरहाभ्यां द्वे इति सूत्रस्य एवमर्थः। अच् रेफः यरि यरि इत्येवं भवति इदं सूत्रं प्रवर्तते चेत्। उदाहरणं हरि अनुभवः, हरि यु अनुभवः। इकारस्य यणादेशः कृतः। हकारः अनन्तरम् अकारः अच् अनन्तरं रेफः अनन्तरं यकारः अनन्तरम् अनुभवः इति। इदानीम् अकारः रेफः यकारः इत्येवं स्थिते अच् रेफः यर् इत्येवं क्रमेण पौर्वापर्येण वर्णानां स्थितिः अस्ति। तस्मात् तत्र अचः पराभ्यां रेफहकाराभ्यां परस्य यरः यकारस्य द्वे वास्तः इति सूत्रानुसारेण तत्र यकारद्वयं क्रियते। ह आ ऋ यु यु अनुभवः। एवम् अच् अचो रहाभ्यां द्वे इत्यत्र रहाभ्यामिति रेफहकाराभ्यां परस्य इत्यर्थः। तत्र रेफेण इदं विशदीकरणम्, इदानीं हकारेण विशदीकरणम् एवं भवति। न ह्यस्ति इत्यादिस्थले न हि अस्ति इत्येवं स्थिते नकारोत्तरवर्ती अकारः अच् भवति। अनन्तरं हि इति हकारः, अनन्तरम् इकारस्य यणादेशः क्रियते अस्ति इति अकारे परे। न आ हु यु अस्ति। इदानीम् अतः परो यः हकारः ततः परस्य यकारस्य द्वित्वम्। एवञ्च न आ हु यु यु अस्ति इत्येवं तत्रापि द्वित्वं सिद्ध्यति। एवम् अचोरहाभ्यां द्वे इति सूत्रं व्याख्यातम्। इदानीम् अनचि च इति सूत्रम् इकोयणिजि इति सूत्र सम्बन्धितया तत्र कौमुद्यां व्याख्यातमस्ति। अत्र इमे अंशाः विचार्यन्ते। अनचि च इति सूत्रस्य विधिसूत्रत्वम्। अनचि इति प्रसज्यप्रतिषेधः आश्रीयते, न तु पर्युदासः तत्फलं। तत्र उदाहरणे आक्षेपः समाधानञ्च। यरोनुनासिके अनुनासिको वा अचोरहाभ्यां द्वे इत्यतः अचः यरः द्वे इत्यनुवर्तते। यर् इत्युक्ते हकारादन्यः सर्वोऽपि हल्। अनचि अचि न भवति इत्यर्थः। अचो हलश्च मध्ये विद्यमानं यरं द्विः उच्चारयेत्। अचः अवसानस्य च मध्ये विद्यमानं यरं द्विः उच्चारयेत् इति सामान्यतः सूत्राशयः।
अनचि चेति सूत्रस्य विधिसूत्रत्वम् अचः यरः द्वे अनचि इति वाक्यद्वयं वाक्यभेदसूचकः चकारः इति अस्माभिः ज्ञातव्यमस्ति। द्वे स्तः इत्युच्यते। कस्य द्वे स्तः? कं वर्णं द्विः उच्चारयेत् इति प्रश्ने अचः परस्य यरः इति विधीयते। अचः परं यरं द्विः उच्चारयेत् इत्येवं विधीयते। एवञ्च अनेन विधिना अचि परे तदभावे च द्वित्वे प्राप्ते अचि तस्य निषेधः उच्यते। सर्वत्र अचः परस्य यरः द्वित्वे प्राप्ते अचि परे द्वित्वं न भवति इति निषेधः उच्यते अनचि इत्यनेन। ते द्वे नाम तद् द्विवारम् यत् द्विः उच्चारयेत् इत्युक्तं तद् अचि न कुर्यात्, अचि न भवतः च इति निषेधवाक्यं विधिवाक्येन समुच्चिनोति चकारः। एवञ्च विधिवाक्येन निषेधवाक्यस्य अथवा निषेधवाक्येन विधिवाक्यस्य समुच्चयार्थमेव अत्र अनचि च इत्यत्र चकारः प्रयुक्तः। तेन तादृशचकारप्रयोगेण तत्र इदं विधिसूत्रम् इति ज्ञायते। एवञ्च अचः परस्य यरः द्वे स्तः अचि परे द्वे न स्तः च इति वाक्यद्वयमत्र। अनचि चेति सूत्रं विधिसूत्रम् इत्यत्र भाष्यकारः एव प्रमाणं। तथा हि एवं सूत्रे भाष्ये गोत्राद नौत्राद इत्यत्र अनचि चेति अच उत्तरस्य यरो द्वे भवतः इति दुर्वचनं न प्राप्नोति इत्युक्तम्। अस्मात् भाष्यवाक्यात् अच उत्तरस्य द्वे भवतः इति दुर्वचनम् इत्युक्तम्। अस्मात् भाष्यवाक्यात् अस्य सूत्रस्य द्वित्वविधायकत्वम् इति भाति। अयं द्वित्वविधिः वैकल्पिकः इति कथं लभ्यते? तत्र पक्षद्वयं। यरोनुनासिके यरोनुनासिकोनुनासिके वा इत्यतः वाग्रहणानुवृत्त्या इति कैयटः। सर्वत्र शाकल्यस्य इति सूत्रेण शाकल्यमते सर्वत्र द्वित्वाभावोक्त्या तदन्यमते तत्सत्त्वाच्च विकल्पसिद्धः इति नागेशः। एवञ्च यरोनुनासिकोनुनासिके वा इति सूत्रात् वाग्रहणम् अनावश्यकम् इति नागेशस्य अभिप्रायः। इदानीम् अनचि इत्यस्य अचि न भवति इत्यर्थः उक्तः। तत् कथम् इति चेत् तत्र समस्तनञः विषये विचारद्वयं पर्युदासो वा प्रसज्यप्रतिषेधो वा इति। यदि अनचि अनच् इति इत्यत्र पर्युदासः तर्हि अज् भिन्ने अच् सदृशे परे द्वित्वं स्यात् इत्यर्थः। तदा हलिपरे इत्यर्थः सम्भवति। तथा च अवसाने वाक् वाक् इत्यादौ हल्परगत्व अभावात् द्वित्वविकल्पो न सिद्ध्येत्। प्रसज्यप्रतिषेधे तु अचि न भवति इत्यर्थः। पर्युदासश्चेत् न अच् अनच् तस्मिन् अनचि इत्येवम् अर्थः। प्रसज्यप्रतिषेधश्चेत् अचि न अनचि इत्यर्थः। इदानीं नादिन्याक्रोशे पुत्रस्य इति द्वित्वनिषेधकं सूत्रम्। आदिनि आक्रोशे इति सप्तम्यन्तः आदिनशब्दो वा आदिनी आक्रोशे इति ङन्तः आदिनी शब्दो वा अस्मिन् सूत्रे इति जिज्ञासा। तत्त्वबोधिनीकारादीनां मते सप्तम्यन्तः आदिनशब्दः न आदिनि आक्रोशे पुत्रस्य इति। हरदत्तमते माधवमते च ङन्तः न आदिनी आक्रोशे पुत्रस्य इति। शेखरकारस्तु ङन्तः आदिनी शब्दः इति मतं सिद्धान्ततया स्वीकरोति। एतच्च उदाहरणपर्यालोचनेन व्याख्यानाद् अवगन्तव्यम् इति तदभिप्रायः। न आदिनी आक्रोशे पुत्रस्य इति। आदिनी शब्दे परे इत्यर्थः। यरोनुनासिके अनुनासिको वा इत्यतः यरः इत्यनुवर्तते। पुत्रशब्दावयवस्य यरः आदिनी शब्दे परे द्वित्वं न स्यात् आक्रोशे गम्यमाने इति सूत्रार्थः। आक्रोशो नाम निन्दा। पुत्रशब्दस्य आदिनी शब्देन सह समासे
पुत्रादिनी इति समस्तं पदं सिद्ध्यति तत्र पु तु ऋ आदिनी इत्यवस्थायाम् उकारात् परस्य तकारस्य रेफे परे नाम अनचिच अनचि परे अनचिच इत्यनेन द्वित्वं प्राप्तं तन्निषिध्यते कदा आदिनी शब्दे परे एवञ्च आदिनी शब्दे परे तकारस्य द्वित्वं न इति कथं संगच्छते मध्ये रेफः विद्यते खलु इति चेत् एकेन वर्णेन व्यवधानं तु यरः सोढव्यम् अन्यथा इदं वचनमेव तत्र व्यर्थं स्यात् अत्र अस्मिन् सूत्रे वार्तिकद्वयं तत्परे च वा हतजग्धयोः इति च वार्तिक द्वे वार्तिके विद्यते तत्र तत्परे च इत्यत्र पुत्रादिनी शब्दे परे पुत्रशब्दस्य द्वित्वं न आक्रोशे इत्यर्थः तथा च पुत्रपुत्रादिनी इत्यत्रापि तत्र द्वित्वनिषेधः क्रियते वा हतजग्धयोः इति वार्तिकम् हतशब्दे परे जग्धशब्दे परे च पुत्रशब्दस्य द्वित्वं वा आक्रोशे अत्र तु विकल्पः क्रियते पुत्रहति पुत्रहति पुत्रजग्धि पुत्रजग्धि पुत्रः हतः अनया पुत्रः जग्धः अनया इति विग्रहः अत्र प्रश्नः अनचिच इत्यनेनैव विकल्पोऽत्र सिद्ध्यति किमर्थं वार्तिकम् इति उत्तरं भवति पुत्रशब्दस्य क्तान्ते परे अनचिच इत्यनेन द्वित्वं भवति चेत् हतजग्धयोरेव परतः आक्रोशे एव इति नियमार्थम् इदं वार्तिकमारब्धम् इति तत्समाधानं तथा च अन्यत्र पुत्रशब्दस्य क्तान्ते परे द्वित्वं न भविष्यति इत्यर्थः